ಅತ್ಯಂತ ಮಹಿಮೆಯುಳ್ಳ ಶಿವಸಹಸ್ರನಾಮವನ್ನು ಕಲಿತಾ ಇದ್ದೀವಿ ಈಗಾಗಲೇ ಎಪ್ಪತ್ತು ಶ್ಲೋಕಗಳನ್ನು ಮುಗಿಸಿದ್ದೀವಿ ಈಗ ಎಪ್ಪತ್ತು ಒಂದನೇ ಶ್ಲೋಕಕ್ಕೆ ಹೋಗೋಣ ವಾಮದೇವಶ್ಚ ವಾಮಶ್ಚ ವಾಮದೇವಶ್ಚ ವಾಮಶ್ಚ ಪ್ರಾಗ್ದಕ್ಷಿಣಶ್ಚ ವಾಮನಃ ಪ್ರಾಗ್ದಕ್ಷಿಣಶ್ಚ ವಾಮನಃ ಸಿದ್ಧಯೋಗಿ ಮಹರ್ಷಿಶ್ಚ सिद्धयोगी महर्षिश्च सिद्धार्थसिद्धिसाधकः सिद्धार्थसिद्धिसाधकः वामदेवश्च वामश्च प्राग्दक्षिणश्च वामनः सिद्धयोगी महर्षिश्च सिद्धार्थसिद्धिसाधकः भिक्षुश्च भिक्षुरूपश्च भिक्षुश्च भिक्षुरूपश्च विपणो मृदुरव्ययः विपणो मृदुरव्ययः महासेनो विशाकश्च महासेनो विशाकश्च षष्टिभागो गवां पतिः षष्टिभागो गवां भिक्षुश्च भिक्षुरूपश्च गवा गवा गवा। विपणो मृदुरव्ययः महासेनो विशाकश्च षष्टिभागो गवां वज्रहस्तश्च विष्कम्बी वज्रहस्तश्च विष्कम्बी चमुस्तम्भन एव चमुस्तम्भन एव च वृत्तावृत्तकरस्तालो वृत्तावृत्तकरस्तालो मधुर्मधुकलोचनः मधुर्मधुकलोचनः वज्रहस्तश्च विष्कम्बी चमुस्तम्भन एव च वृत्तावृत्तकरस्तालो मधुर्मधुकलोचनः वाचस्पत्यो वाचसनो वाचस्पत्यो वाचसनो नित्यमाश्रमपूजितः नित्यमाश्रमपूजितः ब्रह्मचारी लोकचारी ब्रह्मचारी लोकचारी सर्वचारी विचारवित् सर्वचारी विचारवित् वाचस्पत्यो वाचसनो नित्यामाश्रमपूजितः ब्रह्मचारी लोकचारी सर्वचारी विचारवित् ईशान ईश्वरः कालो ईशान ईश्वरः कालो निमित्तस्थो निमित्तं च निमित्तस्थो निमित्तं च नन्दिर्नन्दिकरो नंदी हरिः नन्दिर्नन्दिकरो हरिः ईशानईश्वरकालो निशाचारी नाकवान् निमित्तस्थो निमित्तं च नन्दिर्नन्दिकरो हरिः नन्दीश्वरश्च नन्दी च नन्दीश्वरश्च नन्दी च नन्दनो नन्दिवर्दनः नन्दनो नन्दिवर्दनः भगहारी निहन्ता च बगहारी निहन्ता च कालो ब्रह्मा पितामहः कालो ब्रह्मा पितामहः नन्दीश्वरश्च नन्दी च नन्दनो नन्दिवर्दनः बगहारी निहन्ता च कालो ब्रह्मापितामहः चतुर्मुखो महालिङ्गः चतुर्मुखो महालिङ्गः चारुलिङ्गस्तथैव च चारुलिङ्गस्तथैव च लिङ्गाध्यक्षस्सुराध्यक्षो लिङ्गाध्यक्षस्सुराध्यक्षो योगाध्यक्षो युगावहः योगाध्यक्षो युगावहः चतुर्मुखो महालिंग चारुिंगस्तिंगाध्यक्षसुराध्यक्ष युगवह बीजाध्यक्ष बीजकर्ता बीजाध्यक्ष बीजकर्ता अव्यात्मानुगतो बलः अव्यत्मानोगतो बलः अव्यात्मानुगतो बलः इतिहासस्सकल्पश्च इतिहाससकल्पश्च गौतमोतनिशाचरः गौतमोतनिशाकरः बीजाध्यक्षो बीजकर्ता अव्यत्मानुगतो बलः इतिहासस्सल्पश्च गौतमोतनिशाकरः दम्बोह्यदम्बोवैदम्बो दम्बोह्यदम्बो वैदम्बो वश्योवशकरं वै कलिः वश्यो वशकरः कलिः लोककर्ता पशुपतिः लोककर्ता पशुपति महाकर्ता ह्यनौष महाकर्ता दंबो दंबो्यदंबो वै दश्यो दंबो, वशक लोककर्ता पशुपति महाकर्ता ह्यनौष अक्षर परमं ब्रह्मा अक्षरं परमं ब्रह्मा बलवच्चक्र एव च बलवच्चक्र एव च नीतिहर्नीति शुद्धात्मा नीतिहर्नीति शुद्धात्मा शुद्धो मान्यो गतागतः शुद्धो मान्यो गतागतः अक्षरं परमं ब्रह्मा बलवच्चक्र एव च नीतिर्ह्यनीतिशुद्धात्मा शुद्धो मान्यो गतागतः